लक्ष्मीवदनकञ्जात भानवे भानुतेजसे प्रह्लादपोषकायास्तु लक्ष्मीनृहरये नमः। तप्तस्वर्णसवर्णघूर्णदतिरुक्षाक्षं सटाके सरप्रोत्कम्पप्रणिकुम्भिताम्बरमहोजीयात्तवेदं वपुः व्यात्तव्यात्तमहादरे सखमुखं खड्गाग्रवल्गन्महाजिह्वा निर्गमदृश्यमान सुमहादंष्ट्रायुगोड्डामरम् उत्सर्पद्वलिभङ्गभीषणहनुह्रस्वस्थवीयस्तरग्रीवं पीवरदोष्यतोद्गतनखक्रूरांशु दूरोल्बणं व्योमोल्लङ्घ्य घनाघनोपमघनप्रध्वाननिर्धावितस्पर्धालुप्रकरं नमामि भवतस्तन्नारसिंहं वपुः। प्रह्लादह्लादनानि प्रणतसुरगणप्राणनप्रीणनानि प्रत्यूढस्थेम भीमप्रलयघनघटाघोषणारम्भणानि क्षुभ्युत्सप्ताम्बुधीनि क्षुरपरुषनखक्रीडनक्षुण्णशत्रोः अस्मद्भीतिव्यपोहं विधततु नृहरेरट्टहासाद्भुतानि कल्पान्तोज्जृम्भमाणप्रमथपरिवृढप्रौढलालाटवह्निज्वाला लीढत्रिलोके जनितचटचटध्वानधिक्कारधुर्यः मध्ये ब्रह्माण्डभाण्डोदरकुहरमनेकान्त्यवस्थामवस्थां स्त्यानस्त्यानो ममायन्दलयतु दुरितं श्रीनृसिंहाट्टहासः मध्ये व्यानद्धवातन्धयगुणवलयाधानमन्थानभूभृन्मन्थेन उत्क्षिप्तदुग्धोदधिलहरिमिथस्फालनाचारघोरः कल्पान्तोन्निद्ररुद्रोच्चतरडमरुकध्वानबद्धाभ्यसूयः घोषोऽयं कर्णघोरः क्षपयतु नृहरेरंहसां संहतिन्नः क्षुन्दानो मंशुकल्पावधिसमयसमुजृम्भदम्भोदगुम्भस्फूर्जित् दम्भोलिसङ्घस्फुरदुरुरटनाखर्वगर्वप्ररोहान् क्रीडाक्रोडेन्द्रघोणासरभसविसरद्घोरघूर्घूरवश्रीः गम्भीरस्तेट्टहासो हर हर नृहरे रंहसा अंहांसि हन्यात्।